अथ श्री भवान्यष्टकम्। न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानी। भवाब्धावपारे महादुःखवीरो पपात प्रकामे प्रलोभे प्रमत्तः कुसंसारपाश प्रबद्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि दानं न च ध्यानयोगं न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर्गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः कुदृष्टिः कुवाक्य प्रबन्ध सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा चाड्यवक्त्रः विपत्तौ प्रविष्टः प्रणष्टः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। इति उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णु ब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षिं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिं मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षिं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिं श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां। श्रीचक्राङ्कितबिन्दुमध्य। मध्यवसतिं श्रीमत्समानायिकां श्रीमत्पण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिं श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामां कमलासनार्चितपदां नारायणस्यानुजां वीणा वेणुमृदङ्गवाद्यरसिकां नानाविधाम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिं नानायोगिमुनीन्द्रहृत्सुवसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। ॐ अथ श्रीकालिका कवचम्। श्रीत्रैलोक्यविजयकवचम्। श्रीसदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतेः स्तवनं महत्। आद्यायाः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः। छन्दोऽनुष्टुप् देवता च आद्या काली प्रकीर्तिता। माया बीजं बीजमिति रमा शक्तिरुदाहृता। क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीमाद्या मे शिरः पातु श्रीं कालीं वदनं मम। हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा। नेत्रे पातु जगद्धात्री कर्णौ रक्षतु शाङ्करी। घ्राणं पातु महामाया रसनां सर्वमङ्गला। दन्तान् रक्षतु कौमारी कपोलौ कमलालया। ओष्ठाधरौ क्षमा रक्षेत् चिबुकं चारुहासिनी। ग्रीवान् पायात् कुलेशानी ककुत्पातु कृपामयी। द्वौ बाहू बाहुदा रक्षेत् करौ कैवल्यदायिनी। स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी। पार्श्वे पायादपर्णा मे कटिं मे कमठासना। नाभौ पातु विशालाक्षी प्रजास्थानं प्रभावती। ऊरू रक्षतु कल्याणी पादौ मे पातु पार्वती। जय दुर्गावतु प्राणान् सर्वाङ्गं सर्वसिद्धिदा। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेत् आद्या काली सनातनी। इति ते कथितं दिव्यं त्रैलोक्यविजयामिधं कवचं कालिका दिव्या आद्यायाः परमाद्भुतं। पूजाकाले पठेद्यस्तो आद्याधिकृतमानसः। अथ श्री ललिता पञ्चकम्। प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम्। प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम्। प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम्। पद्माङ्कुशध्वज सुदर्शन लाञ्छनाढ्यम्। प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम्। विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति। श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते। तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। इति श्रीमच्छङ्कराचार्यकृतं ललिता पञ्चकं सम्पूर्णम्। अथ श्रीकामाख्या देवी कवचम्। महादेव उवाच। शृणुस्व परमं गुह्यं महाभयनिवर्तकं कामाख्यायाः सुरश्रेष्ठ कवचं सर्वमङ्गलम्। यस्य स्मरणमात्रेण योगिनी डाकिनी गणाः राक्षस्यो विघ्नकारिण्यो याश्चान्या विघ्नकारिकाः। क्षुत्पिपासा तथा निद्रा तथा न्ये च विघ्नदाः दूरादपि पलायन्ते कवचस्य प्रसादतः। निर्भयो जायते मत्यः तेजस्वी भैरवो यमः। समासक्तमनश्चापि जपहोमादिकर्मसु भवेच्च मन्त्रतन्त्राणां निर्विघ्नेन सुसिद्धये। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु यां यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्व रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेदं च नाभिं च सुरसुन्दरी। पादाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थि मज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यत्स्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्या भयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधिको भवेत्। न तं स्पृशेदभयं घोरं मन्त्रसिद्धिविरोधकं जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाहौ वा कवचं महत् अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः पदवीं याति सत्यं सत्यं न संशयः। ॐ श्रीकामाख्या देव्यै नमः। न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानी। भवाब्धावपारे महादुःखभीरुः पपातप्रकामी प्रलोभी प्रमत्तः। कुसंसारपाश प्रबद्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि दानं न च ध्यानयोगं न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित्। न जानामि भक्तिं व्रतं वापि मातर्गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः। कुदृष्टिः कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित्। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अनाथो दरिद्रो जरारोगयुक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः। विपत्तौ प्रविष्टः प्रणष्टः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अथ श्री कनकधारास्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति। भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधती वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजितः श्रुतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मधुविद्विषोऽपि ईषन्निषेदतु मयि क्षणमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं जयन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताया तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीडितायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वामुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमालिशोभे भगवति हरिवल्लभे मनोज्ञे। त्रिभुवनभूतिकरे प्रसीद मह्यं। दिग्घस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः। स्तुवन्ति ये स्तुतभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभाविनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री मङ्गलचण्डिकास्तोत्रम्। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः। दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्नृणां मन्त्रसिद्धिर्भवेद्यस्य स विष्णुः सर्वकामदः। ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं। देवीं षोडशवर्षीयां शश्वत्सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कबरीभारं मल्लिकामाल्यभूषितं बिम्बोष्टिं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पोतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने। प्रयतः सङ्कटग्रस्तो येन तुष्टावशङ्करः। शङ्कर उवाच रक्ष रक्ष जगन्मातर्देवी मङ्गलचण्डिके हारिके विपदां राशेर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनी सारे च मङ्गलाधारे पारे च सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये च मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत् तदमङ्गलम्। ॐ चंद्रघंटायै नमः। हिंदू धर्म में चंद्रघंटा देवी महादेवी का तीसरा नवदुर्गा का स्वरूप है, जो पूजा नवरात्रि के तीसरे दिन मनाया जाता है। वह चंद्रघंटा भगवती की उपासना विभिन्न प्रकार के रोग, सभी पाप, कष्ट, शारीरिक कष्ट, मानसिक क्लेश और प्रेत बाधाएं नष्ट हो जाती हैं। इसीलिए नवरात्रि के तृतीय दिवस माता चंद्रघंटा की हम सभी स्तुति करते हैं। ओम चंद्रघंटायै नमः। पिंडज प्रवरारूढ़ा चंद्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चंद्रघंटेति विश्रुता। ध्यानं वंदे वाञ्छितलाभाय चंद्रार्धकृतशेखरां सिंहारूढं दशभुजां चंद्रघंटां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तं कपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बिनीं। स्तोत्रम्। आपदुद्धारिणी त्वं हि आद्या शक्तिः शुभा परा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। कवचं रहस्यं शृणु वक्ष्यामि शैवेसी कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकं विना न्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं। कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। ॐ श्रीमहालक्ष्म्यष्टकम्। इन्द्र उवाच। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मि नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रपूते सदा देवी महालक्ष्मि नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मि नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर्महालक्ष्मि नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मि नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। अथ श्री धनलक्ष्मीस्तोत्रम्। श्रीधनदा उवाच। देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्युवाच। ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपाय मञ्जसैव धनप्रदम्। श्रीशिव उवाच। पूजयन् पार्वती वाक्यम् इदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं। धनदं श्रद्धानानां सद्यः सुलभकारकं। योगक्षेमकरं सत्यं सत्यमेव वचो मम। पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदाशु नाशमेति दरिद्रता। भूभवान् शभवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं। धर्मदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहं। धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरं। रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि। आरक्तचरणां भोजे सिद्धिसर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते। जातरूपमणिन्द्वादि भूषिते भूमिभूषिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते। हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने। ॐ अथ श्री कालिकाष्टकं विनियोगः। ॐ श्रीकालिका अष्टकस्तोत्रस्य श्रीमच्छङ्कराचार्य ऋषिः अनुष्टुप् छन्दः श्रीकालिका देवता भगवती काली प्रसन्नार्थं पाठे विनियोगः। अथ ध्यानम्। गलद्रक्तमुण्डावली कण्ठमाला महोघोर रावासुदंष्ट्रा कराला विवस्त्रा श्मशानालया मुक्तकेशी महाकाल कामाकुला कालिकेयं भुजे वामयुग्मे शिरोसीं दधाना वरं दक्षयुग्मे भयं वै तथैव। सुमध्यापि तुङ्गस्तनाभारनम्रा लसद्रक्तसृक्कद्वया सुस्मितास्या शवद्वन्द्वकर्णावतंसा सुकेशी लसत्प्रेतपाणिं प्रयुक्तैककाञ्ची शवाकारमञ्चाधिरूढा शिवाभिश्चतुर्दिक्षु शब्दायमानाभिरेजे। अथ स्तुतिः। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्रीन् समाराध्य कालीं प्रधाना बभूवुः। अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृत्पोषिणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विन्दन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यान् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवाः। सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदाविर्भवते। जपध्यान पूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवाः। चिदानन्दकन्दं हसन्मन्दमन्दं शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विन्दन्ति देवाः। महामेघकाली सुरक्तापि शुभ्रा कदाचिद्विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः। क्षमस्वापराधं महागोप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः। यदि ध्यानयुक्तं पठेद्यो मनुष्य तदा सर्वलोके विशालो भवेच्च। गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयं न विन्दन्ति देवाः। स्वरूपं त्वदीयं न विन्दन्ति देवाः। स्वरूपं त्वदीयं न विन्दन्ति देवाः। इति श्रीमच्छङ्कराचार्य विरचितं श्रीकालिकाष्टकं सम्पूर्णम्। ॐ अथ श्री भद्रकाली स्तुतिः। ब्रह्म विष्णु ऊचतुः। नमामि त्वां विश्वकर्त्रीं परेशीं नित्यामाद्यां सत्यविज्ञानरूपां वाचातीतां निर्गुणां चातिसूक्ष्मां ज्ञानातीतां शुद्धविज्ञानगम्यां पूर्णां शुद्धां विश्वरूपां सुरूपां देवीं वन्द्यां विश्ववन्द्यामपि त्वां सर्वान्तस्थामुत्तमस्थानसंस्थां कालीं विश्वसम्पालयित्रीं मायातीतां मायिनीं वापि मायां भीमां श्यामां भीमनेत्रां सुरेशीं विद्यां सिद्धां सर्वभूताशयस्थां ईडे कालीं विश्वसंहारकर्त्रीं। नो ते रूपं वेत्तिशीलं न धाम नो वा ध्यानं नापि मन्त्रं महेशी सत्तारूपे त्वां प्रपद्ये शरण्ये विश्वाराध्ये सर्वलोकैकहेतुम्। द्यौस्ते शीर्षं नाभिदेशो नभश्च चक्षुंसि ते चन्द्रसूर्यानलास्ते उन्मेषास्ते सुप्रबोधो दिवा च रात्रिर्मातश्चक्षुषोस्ते निमेषम्। वाक्यं देवा भूमिरेषा नितम्बम् पादौ गुल्फं जानुजङ्घस्त्वधस्ते प्रीतिर्धर्मो धर्मकार्यं हि कोपः सृष्टिर्बोधः संहृतिस्ते तु निद्रा। अग्निर्जिह्वा ब्राह्मणास्ते मुखाब्जम् सन्ध्ये द्वे ते भ्रूयुगं विश्वमूर्तिः श्वासो वायुर्बाहवो लोकपालाः क्रीडा सृष्टिः संस्थितिः संहृतिस्ते एवं भूतां देवि विश्वात्मिकां त्वां कालीं वन्दे ब्रह्मविद्यास्वरूपां मातः पूर्णे ब्रह्मविज्ञानगम्ये दुर्गे पारे साररूपे प्रसीद। दुर्गे पारे साररूपे प्रसीद। इति श्रीमहाभागवते महापुराणे ब्रह्मविष्णुकृता भद्रकालीस्तुतिः सम्पूर्णा। ॐ अथ श्री लक्ष्म्यष्टकम्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ञानम् ईशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु, सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता, ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्, सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्, मोहात् स ब्रह्महा भवेत्। ॐ अथ श्री जानकीकृतं पार्वतीस्तोत्रम्। जानकी उवाच। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरीपतिमर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्वाशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छा श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वाः नारायणि नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्तिसम्पत्तिवृद्धयः। एतास्तु कलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्कर सौभाग्ययुक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन याः स्तुत्वा समाप्ति दिवसे शिवां नमन्ति परया भक्त्या तालभन्ति हरिं पतिम्। इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। इति श्रीब्रह्मवैवर्तपुराणे जानकीकृतं पार्वतीस्तोत्रम्। अथ श्रीदुर्गाष्टोत्तरशतनामस्तोत्रम्। ईश्वर उवाच। शतनाम प्रवक्ष्यामि शृणुष्व कमलानने। यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भव प्रीता भवानी भवमोचनी। आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी। पिनाकधारिणी चित्रा चण्डघण्टा महातपाः। मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः। सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी। अनन्ता भाविनी भाव्या भव्या भव्या सदागतिः। शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा। सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी। अपर्णानेकवर्णा च पाटला पाटलावती। पट्टाम्बरपरिधाना कलमञ्जीररञ्जिनी। अमेयविक्रमा क्रूरा सुन्दरी सुरसुन्दरी। वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता। ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा। चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः। विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा। बहुला बहुलप्रेमा सर्ववाहनवाहना। निशुम्भशुम्भहननी महिषासुरमर्दिनी। मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी। सर्वासुरविनाशा च सर्वदानवघातिनी। सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा। अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी। कुमारी चैककन्या च कैशोरी युवती यतिः। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। महोदरी मुक्तकेशी घोररूपा महाबला। अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी। नारायणी भद्रकाली विष्णुमाया जलोदरी। शिवदूती कराली च अनंता परमेश्वरी। कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। य इदं प्रपठे नित्यं दुर्गा नाम शताष्टकं। नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तिनमेव च। चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीं। कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं। पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं। तस्य सिद्धिर्भवेद् देवी सर्वैः सुरवरैरपि। राजानो दासतां यान्ति राज्ये श्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण। विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः। भौमावास्या निशामग्रे चन्द्रे शतभिषां गते। विलिख्य प्रपठित स्तोत्रं स भवेत् सम्पदां पदं। स भवेत् सम्पदां पदम्। ॐ श्री जगदम्बिकार्पणमस्तु। दशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटाघोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यां माद्यगुरोराद्यां आद्यानाथप्रपूजितां श्रीदुर्गाधनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरीं बालाम् अबलागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्याम् अनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोभिनीं प्रणमामि जगत्तारां सारं मन्त्रार्थसिद्धये। फलश्रुतिः इत्येवं ववरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वैगिरिनन्दिनी। कुजवारे चतुर्दश्याम् अमायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। श्रीमुण्डमालातन्त्रे एकादशपटले महाविद्यास्तोत्रं सम्पूर्णम्। अथ श्रीभगवती स्तोत्रम्। जय भगवती देवी नमो वरदे, जय पाप विनाशिनि बहुफलदे, जय शुंभ निशुंभ कपालधरे, प्रणमामि तु देवि नरार्तिहरे। जय चन्द्रदिवाकरनेत्रधरे जय पावकभूषितवक्त्रवरे। जय भैरवदेहनिलीनपरे जय अन्धकदैत्यविशोषकरे। जय महिषविमर्दिनि शूलकरे जय लोकसमस्तकपापहरे। जय देवी पितामह विष्णुनुते जय भास्कर शक्र शिरोवनते। जय षण्मुख सायुध ईशनुते जय सागर गामिनि शम्भुनुते। जय दुःख दरिद्र विनाशकरे जय पुत्र कलत्र विवृद्धिकरे। जय देवी समस्त शरीरधरे जय नाक विदर्शिनि दुःख हरे। जय व्याधि विनाशिनि मोक्ष करे जय वाञ्छितदायिनि सिद्धिवरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्नियतः शुचिः गृहे वा शुद्धभावेन प्रीता भगवती सदा।